ऋषिकल्पानां परमविदुषां मान्यानां मधुसूदन ओझा महोदयानां कृतिषु अन्यतमा कृतिः अम्भोवादः इति अयं ग्रन्थः। ब्रह्मविद्यायाः सृष्टितत्त्वस्य सिद्धान्तभूतः अयं ग्रन्थः। यद्यपि अस्य ग्रन्थस्य उपजीव्यत्वेन ऋग्वेदस्य नासदीयसूक्तमस्ति, तथापि विषयप्रतिपादनाय वेदवाङ्मयस्य अन्येषामपि ग्रन्थानाम् उद्धरणं यत्र तत्र आचार्याः ओझामहोदयाः कुर्वन्ति। अत्यन्तं वैज्ञानिकम् अमुं ग्रन्थं यथा अहम् अवगच्छामि तत् यथामति विदुषाम् अस्मिन् समवाये प्रस्तौमि। ग्रन्थारम्भे सृष्टेः मूलतत्त्वं यदस्ति किञ्चिदिति उक्त्वा तस्य तनुद्रवघनप्रभेदतः तिस्रः अवस्थाः आचार्यैः वर्णिताः। तनुघनयोर्मध्ये द्रवावस्था विद्यते। द्रवेव तनुत्वं नाम सूक्ष्मत्वम् आप्नोति, तद्वत् घनत्वं नाम स्थूलत्वमपि आप्नोति। द्रवः तनुरूपेण यदा आप्नोति तदा तत् आपः इति उच्यते। यदा द्रवः घनरूपेण तिष्ठति तदा वारि इति नाम अभिदधाति। पुनश्च अयमेव द्रवः अम्भः इति उक्तः। तस्मात् आपश्च वाश्च अम्भश्च इति द्रवस्य तिस्रः अवस्थाः वर्णिताः। जगतः बीजम् अम्भः इति प्रतिपादितम्। अम्भः यदा व्याप्नोति तदा तनुत्वम् आप्नोति, तथैव संकोचम् आगत्य घनत्वम् इति। घनावस्थायाम् अम्भः पृथ्वीरूपं प्राप्नोति। अस्यां पृथिव्यां वृक्षाः अपरे च जीवाः जायन्ते। यदा एतत् प्रसरति तदा वायुभावम् अवाप्य वायोः घर्षणात् अग्निः जायते। अतः अग्निवायोः भिन्नत्वं नास्ति इति आचार्याः प्रतिपादयन्ति। द्रवस्य त्रिविधः प्रवाहः वर्णितः। तत्र द्रवरूपमिति प्रथमः, तेषरूपमिति द्वितीयः, एवं च उभयरूपः प्रवाहः इति तृतीयः प्रकारः। द्रवस्य द्रव्यरूपेण परिणामः सर्गः नाम सृष्टिः इति उच्यते। सृष्टौ द्रव्याणि भिन्नानि रूपाणि स्वीकुर्वन्ति। अन्नं द्रव्यमिति अभिहितम्। अनेन रक्तरसादीनां निर्मितिः भवति, ततश्च रेतः जायते। रेतरसादिभिः शरीरं निर्मीयते। एतत् सर्वं द्रवस्य द्रवत्वमिति प्रतिपद्यते। वायोः, जलस्य, दीपार्चेः, शब्दस्य, प्रकाशस्य, सूर्यरश्मेः दूरं प्रसरणं सर्वमेतत् द्रवस्य देशरूपप्रवाहः इति उच्यते। वृक्षस्य ऊर्ध्वं प्लवनं, कृशाङ्कुरस्य पीनत्वम् इत्यादि द्रव्यान्यता, देश विभिन्नता इति सर्वत्र द्रवेव कारणम्। एवमेव संसारचक्रस्य नैरन्तर्येण प्रवाहः, तस्मिन् परिवर्तनं च अत्र द्रवेव कारणम्। आत्मनः संसरणं द्रवात् भवति। अतः द्रवात्मनः आपः जगतः मूलकारणमिति उपरि प्रदत्तैः दृष्टान्तैः प्रतिपादयन्ति आचार्याः। चतुसृष्टिः निर्विशेषः यः आत्मा यत् प्रथमं तत्त्वमिति प्रतिपादितं, ततः लोकः, लोकपालः, अन्नं, भोगायतनं च इति चतुर्धा सृष्टिः समुद्भूता। पुनश्च सृष्टेः प्राक् अव्यक्ततरं सत्यं ब्रह्म आसीत्, यतः अम्भः, मरः, मरीचि, अपश्च इति चत्वारः लोकाः समुत्पन्नाः। अम्भः द्यौः, अन्तरिक्षं मरीचिः, पृथिवी मरः, पातालादीनि अधोभुवनानि आपः इति वर्णिताः। एवमेव चत्वारः लोकाः प्रतिपादिताः। लोकपाल प्रसंगे प्रतिपाद्यते यत् अद्भ्यः एकः पुरुषः समुद्भूतः। सः परमेष्ठी नाम्ना अभिहितः। अयं परमेष्ठी सृष्टिविधानोन्मुखः सन् श्रमेण तपश्चकार। तस्मिन् संवत्सरकाले हिरण्मयाण्डम् अभूत् इति आशयः प्रतिपादितः। हिरण्मयाण्डे वाक्, त्वक्, प्राणः, रेतः, अग्निः, वायुः, दिशः, सोमः, मृत्युः, वनस्पतिः, आपश्चेति देवताः समुद्भूताः। अग्निः, वायुः, रविश्च अग्नेः एव रूपाणि, तद्वत् दिशः, सोम, मृत्युः इति सोमरूपाः। एवमेव अग्नि सोमौ इति देवतानां द्विविधा जातिः प्रतिपादिता। अग्निः, वायुः, सूर्यः इति त्रयः देवाः, सोमभुजः इति उक्तः। अयमेव भोग यज्ञः इति अभिहितः।
सैव आत्मा। अग्निः वायुः सूर्यश्चेति एतेषां लोकत्रयत्वेन संकल्पना कृता। एतैः लोकत्रयस्य प्राणाः धार्यन्ते। प्राणाग्निरूपाः एते देवाः लोकत्रये तिष्ठन्ति। एतेषु अग्निः पृथिव्यां, वायुः अन्तरिक्षे, सूर्यश्च द्युलोके तिष्ठति। चतुसृष्टिषु तृतीयं घटकम् अस्ति अन्नम्। प्राणः अन्नादः इति उक्तः, तस्मात् प्राणः अन्नानि भोक्तुं सर्वथा यतते। अन्नस्य अत्र मूर्तिः इति अभिधानं वर्तते। अन्नरूपा मूर्तिः अद्भ्यः बभूव। मूर्तिरेषा देवतानाम् अन्नम् इति प्रतिपादितम्। आयतनं तु चतुर्थं घटकम्। आयतन निरूपणे प्रतिपाद्यते यत् सर्वा देवताः यत्र निविष्टाः भवेयुः तादृक् परिमितम् आयतनं परमेष्ठिना निर्मितम्। तत्रादौ कृमि कीट विहगादीनां निर्माणं कृत्वा सः अन्ते मनुष्यं सुकृतं चकार। ततः एते देवाः वाक्प्राणचक्षुमनः रेतः इत्यादि रूपेण मनुष्येषु प्रविष्टाः। एवंविध चतुसृष्टि आचार्यैः प्रतिपादितः। तनुघनरूपम् अम्भः सृष्ट्यादौ यत् अव्यक्तमासीत् तत् व्यक्तिभावम् आप्तुं प्रवृत्तम् अभवत्। सलिलनाम्नः अम्भसः अपां सृष्टिः अभवत्। द्रवः स्वयंभुः सश्च परमेष्ठि इति उक्तः। सलिलम् अपरूपं वायुरूपं च आप्नोति। सलिलं वायुना सह बुद्बुद्रूपम् अंडं विधत्ते। बुद्बुद्रूपाणाम् अंडानां कारणभूतं यत् अव्यक्तरूपम् आसीत् तत् अप्सु प्रविश्य प्रमितिं निरुद्धभावम् आचष्टे। तत् हिरण्यगर्भः इति उच्यते। वायुवत् सलिलं यत् निरुद्धं तत् घर्षणेन अत्युष्णताम् आप्नोति। अतः अंडमपि हिरण्मयं संजायते। अपोमयं सलिलं समुद्रः इति उक्तः। अयं समुद्रः अंडं परितः व्याप्नोत्। तदा अनन्तानि अंडानि संजातानि। समुद्रेण परिवेष्टितं ब्रह्माण्डं तमसा नीलम् आसीत्। आकाशे विविधानि अंडानि तारा नक्षत्ररूपेण परिव्याप्तानि दृश्यन्ते। ब्रह्माण्डस्य नाभौ प्रथमा या पृथिवी सा सूर्यः इति उक्तः। यः उष्णतां प्रयच्छति। ततः लघ्वाकाराः नैकाः पृथिव्यः ब्रह्माण्डे समुद्भूताः। ततः वृत्ताकार मूर्तिः प्रबभूव यस्याः विराट् इति अभिधानम्। विराडेव अन्नरूपेण व्यक्ति भवति तथा च अन्नरूपेण स्वयं भुज्यते, भोक्तृत्वमपि अधिगच्छति। हिरण्मयः विराट् अग्नित्वेन वर्णितः। अयम् अग्निः द्विविधः, चित्यः चितेनिधयः। चित्याग्निः मर्त्यः नाम शरीरम्। चितेनिधय अग्निः अमृतत्वम् आप्नोति, येन अयं देही अर्थात् आत्मात्वेन अभिहितः। अंडरूप शरीरे हिरण्यगर्भः आत्मा ब्रह्म इति उच्यते। ब्रह्मणः अंडं नाम शरीरं, तस्मात् तस्य ब्रह्माण्डम् इति नामधेयम्। सर्वेपि विराजः ब्रह्माण्डे उद्भूताः, तस्मात् विराड्भ्यः सृष्टिरुद्भूता इति प्रतिपाद्यते आचार्यैः। पृथ्वीषु विद्यमानः एकः एव सूर्यः द्युरिति उक्तः। दिवस् पृथिव्योः अन्तः अवस्थितः वियत् नाम आकाशः अन्तरिक्षरिति उक्तः। दिवस् पृथ्वी अन्तरिक्षाश्च त्रिलोकी इति उच्यते। तावत् यावत् सूर्यप्रकाशः त्रिषु लोकेषु परिव्याप्नोति तत् ब्रह्माण्डम् इति उच्यते। लोकत्रये सर्वत्र परिव्याप्तः हिरण्यगर्भः स्त्री-पुरुषभेदात् द्विधा स्वयं विभक्तः। यत्र सोमाख्यः स्त्री, पुरुषाख्यः अग्निरुक्तः। विराजे प्रतिष्ठितः चितेनिधयः अग्निः प्रजानां मूलकारणं, यस्मात् ऋषि पितृदेवासुराः सृष्टाः। एवमेव स्वयंभू परमेष्ठी हिरण्यगर्भः विराट् च इति चतुर्भ्यो सृष्टेः कारणम्। एवमेव द्रवस्य पेलव घनौ इति द्वे अवस्थे सृष्टेः मूलकारणं, यतः अयं चतुर्व्यूहः समुद्भूतः। विराट् स्वरूपं प्रतिपादयितुम् आचार्याः प्रतिपादयन्ति। विराट्, अतिविराट्, महाविराट्, क्षुद्रविराट्, जन्तुविराट्, भ्रूणविराट् इति नाम्ना पंचधा विभक्तः। एतेषु महाविराट्, क्षुद्रविराट् च परौ, जन्तुविराट्, भ्रूणविराट् च अवरौ। एतेभ्यः चतुर्भ्यः भिन्नः परादपि परः अतिविराट् इति प्रतिपादितम्। एतेषु विभागेषु जन्तुविराट्
विराट नाम्ना प्रसिद्धः यतः सर्वेपि देहिनः समुत्पादिताः। देहेषु शोणितशुक्रगः कीटः भ्रूणविराज इति उक्तः। ब्रह्माण्डस्य केन्द्रे स्थितः तपमानः सूर्यः प्रधानविराट् इति उच्यते। अयमेव प्रधानविराट् महाविराट् इति नाम्ना ख्यातः। अन्ये सर्वेपि विराजः महाविराजम् अनुसरन्ति इति प्रतिपादितम्। अनन्तः सूर्यः यस्मिन् वियति तिष्ठति सोऽपि आकाशः असीमकायः वर्तते। सैव आकाशः स्वयंभूरूपः परमेष्ठिरूपः इति प्रतिपादितः। सर्वेषाम् अन्नानां कोशः अतिविराट् अन्येभ्यः विराट्भ्यः पृथक् इति अभिहितः। आद्यः विश्वात्मकः परिपूर्णरूपः अतिविराट् अव्यक्तोऽपि व्यक्तः भवति। यैः विषयैः अयम् अतिविराट् परिपूर्णः तैः विषयैः अन्ये अपि चत्वारः महाविराट्, क्षुद्रविराट्, जन्तुविराट् एवं च भ्रूणविराट् परिपूर्णाः सन्ति। यद्यपि एते पञ्चभेदाः विराजः एव अंशाः तथापि अतिविराट् अपेक्षया अन्ये चत्वारः भिन्नाः। एवं प्रतिपाद्यते यत् अतिविराट् एकः आयतनरहितः असीमः शरीरविहीनः अस्मात् परः अन्यः नास्ति। परन्तु विराजः अन्ये चत्वारः भेदाः मिताः आयतनयुक्ताः शरीरिणः अन्येभ्यः अन्नं गृह्णन्ति अतः अन्नदाः तस्मात् पराश्रिताः। देवानां भूतानां च समुद्भवनं त्रिलोकीमूलकम्। त्रिलोकी देहरसम् अश्नाति अतः देवाः भूताश्च ततः प्रजायन्ते। एवं च त्रिलोक्याः रसम् अश्नन् भूतानां देवानां च परिपोषणं भवति। सूर्यः भूमिरसम् अत्ति तस्मात् धूमः अंगिराः प्राणाश्च भूमेः च्युताः भवन्ति। परन्तु यदा भूमिः सूर्यात् रसम् अत्ति तदा भूम्यां प्राणः उपहितः भवति। एवमेव भूमिसूर्ययोः परस्परात् रसग्रहण प्रक्रिया प्रचलति। प्राणात्मकोऽयं सूर्यः समुद्रगर्भे विचरति तदा सुपर्ण इति तस्य नामधेयम्। अत्र भूमिसूर्ययोः नैरन्तर्येण प्रचाल्यमाना एषा प्रक्रिया अनुग्राह्य अनुगृहीत भावम् आदधाति। अमुम् आशयं स्पष्टयितुं महर्षिः सध्री तपस्पुत्रः धर्मः अनयोः प्रसङ्गम् उपस्थापयन्ति आचार्यः अधुदत्तेन रूपमन्त्रेण। मन्त्रोऽयम् एकः सुपर्णः स समुद्रम् आविवेश स इदं विश्वं भुवनं विचष्टे तं पाकेन मनसा पश्यमन्ति तस्तं माता रेढे स उरेढि मातरम्। एवमेव इदं विश्वं सर्वम् अन्येभ्यः यच्छति तद्वत् अन्येभ्यः स्वीकरोति च। एतदेव परस्पर आदानप्रदानं यज्ञः इति प्रतिपादितम्। अतः इदं सम्पूर्णं विश्वं यज्ञाधिष्ठितम् इति आचार्याः ओझा महोदयाः प्रतिपादयन्ति। सृष्टि प्रक्रियायां परात् परः विराट् परमेश्वरः, महाविराट् महेश्वरः, क्षुद्रविराट् ईश्वरः, जन्तुविराट् जीवः एवं च भ्रूणविराट् जीवाणुः इति विराट् स्वरूपम् उक्तम्। चतुर्भिः जगद्भिः विश्वनिर्मितिः। भ्रूणजगत्, जीवजगत्, पृथ्वीजगत्, अण्डजगत् इति चत्वारः जगत् संकल्पिताः। शरीरानुगताः समस्ताः भ्रूणः एकबुद्धिविषयाः भ्रूणजगत् इति उक्ताः। पृथ्वीतले सर्वेपि शरीरिणः एकबुद्धिविषयाः जीवजगत् इति नाम्ना अभिहिताः। ब्रह्माण्डे अवस्थिताः सर्वाः पृथिव्यः एकबुद्धिविषयाः पृथ्वीजगतं निर्मान्ति। समुद्रे वर्तमानाः सर्वेपि सूर्याः एकबुद्धिविषयाः संगृहीताः अण्डजगतं निर्मान्ति। एकत्र संगृहीताः एते चत्वारः जगतः विश्वमिति प्रतिपादयन्ति आचार्यवर्याः। ग्रन्थेऽस्मिन् उपासना विषये आचार्याणां प्रतिपादनं भवति। जगतः प्रपञ्चस्य विश्वस्य वा सिद्धान्तभूतं तत्त्वं प्रतिपाद्य एतस्य व्यावहारिकं रूपं प्रतिपादयन्ति आचार्याः। उपासना इति प्रकरणे यत् तत्त्वं सर्वादिः अव्यक्तत्वेन पूर्वं प्रतिपादितं तत् उपासनायां विष्णुरिति उक्तः। विष्णोः ब्रह्मणः उत्पत्तिः यः स्वयंभूः परमेष्ठिसंज्ञः हिरण्यगर्भश्च इति विविधसंज्ञकः भवति। अग्निरूपः विराट् यश्च खलु अन्नभुक् सैव रुद्रसंज्ञकः संवत्सरात्मकः अग्निः देवमयः शिवः परिकीर्तितः। संवत्सराग्नेः
कुमारः समुद्भूतः यः अष्टमूर्तिः पशुपतिः इति नाम्ना अभिहितः। अतः शिवः अग्निरेव अन्यत् रूपं प्रतिपादितं। पूर्वं प्रतिपादितः अव्यक्तः अनन्तः असीमः भवति। सृष्टेः लये प्राप्ते अव्यक्तः एव शिष्यते, स च निष्पन्दः सर्वव्यापी तिष्ठति। समस्ता सृष्टिः तस्य गर्भे लीना सर्वात् लीना भवति, तस्मात् सः हिरण्यगर्भ इति उक्तः। अयं हिरण्यगर्भः प्रथमः शरीरी, सैव अव्यक्तः आत्मा, सैव विष्णुः अतिरिच्य अन्यः नास्ति। अस्यैव नाभौ ब्रह्मणः उत्पत्तिः अभवत्। अयं ब्रह्मा प्रजापतिः, यतः ऋषि पितृ देवासुर गन्धर्व मनुष्याः यतः पंचप्रजाः प्रजायन्ते। ऋषि प्राणेभ्यः पितृप्राणाः सृष्टेः बीजरूपाः उत्पादिताः। ब्रह्मा पितृगणस्य पिता अस्ति, अतः हिरण्यगर्भः पितृगणस्य पितामहः इति उक्तः। ब्रह्मा विष्णु रुद्ररूपः हिरण्यगर्भः त्रिरूपात्मकः वर्तते। वैश्वानररूपः यज्ञः सृष्टिरक्षकः। हिरण्यगर्भे वैश्वानरः पूर्णतः अधिष्ठितः। अस्मिन् वैश्वानरे कृत्स्नः यज्ञः प्रतिष्ठितः। यज्ञस्य रक्षकः हिरण्यगर्भः विष्णुरेव, यतोहि विष्णुः यज्ञमयः उक्तः। यज्ञात्मकः विष्णुः हिरण्यगर्भस्य अन्यत् रूपम्। यज्ञः वैश्वानरस्य एव रूपं, यः सृष्टिं रक्षति। रुद्ररूपः हिरण्यगर्भः स्वयं भूतः अस्ति, सर्वेषामपि भूतानाम् अधिष्ठानं च वर्तते। अयमेव प्रलये काले समस्तानां भूतानां संहारं करोति। अयं सर्वभूतानाम् अधीश्वरः हिरण्मयः अग्निमयः रुद्रः उक्तः। एते त्रयः देवाः हिरण्यगर्भे एकमूर्तित्वेन अधिष्ठिताः। त्रिमूर्तिरूपः हिरण्यगर्भः त्रिलोकीम् अधितिष्ठति, तस्मात् इमां सृजति, पालयति, संहरति च। आशयममुं स्पष्टीकर्तुम् अधोलिखितं रुचम् उद्धरति आचार्यः। हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत्, स दधार पृथिवीं द्यामुतेमां, कस्मै देवाय हविषा विधेम। अस्मात् हिरण्यगर्भात् परमपि अपरमपि किञ्चित् नास्ति। एतस्मात् महत्तरं किमपि नास्ति, नापि अन्यान् किमपि अस्ति। वृक्ष इव ध्रुवः दिवि तिष्ठन् अयं पुरुषः आत्मारूपेण अखिलं प्रपञ्चं व्याप्नोति। अत्र विष्णुः चतुर्विधं रूपं प्रतिपादयति आचार्यः। हिरण्यगर्भः विष्णुः अव्यक्तत्वात् कृष्णः, अनन्तश्च द्रवात्मत्वेन अपोमयः, व्यक्तरूपः सत्यः। अव्यक्तः हिरण्यगर्भः जलावृत्तत्वेन समुद्रशायी वर्तते। क्रिया प्रधानतया अयं यज्ञमूर्तिः। ततः चतुर्थरूपः वैकुण्ठविष्णुरिति ख्यातः। अव्यक्ततमम् आद्यम् इदं तत्त्वं नर इति अभिहितम्। अस्मात् नरात् आपः प्रसूताः, अतः अपां नार इति अभिधानम्। नारस्य तत्त्वमिदम् अयनम्, अतः तत्त्वस्यास्य नारायणः इति प्रसिद्धिः। एवमेव विष्णुः कृष्ण सत्य यज्ञ वैकुंठ विष्णुरिति चतुर्विधं रूपं प्रतिपादितम्। चतुर्विधैः रूपैः अयं विष्णुः समस्ते प्रपञ्चे परिव्याप्तः। एतैः चतुर्भिः विधैः उपासकाः सिद्धिं प्राप्तुं प्रयतन्ते। वैराज सृष्टिः चित्याग्निरूपे विराजी हिरण्मयः अग्निः आत्मात्वेन प्रतिष्ठितः। सैव हिरण्मयः अग्निः चितनिधेयः प्राणः सर्वेषु विराट्सु सूर्यात् क्रमते। महाविराट रूपेण वर्तमाने सूर्ये हिरण्मयः स्वयंभू हिरण्यगर्भः संबभूव। तस्मात् ऋष्यादयः आदौ सम्भूताः, यैः सृष्टिः प्रसूता। हिरण्मयः पुरुषः सर्वेषां शास्ता, तेन प्रेरितः देहः विविधासु क्रियासु प्रवर्तते। तमेव हिरण्मय पुरुषं पूर्वसूरयः प्रजापतिः ब्रह्म अग्निः इंद्रः प्राणः मनुः इत्यादिभिः नामभिः वदन्ति। हिरण्यगर्भात् विराजः समुत्पन्नः। विराट्भ्यः सृष्टिः पृथक् अस्ति।
विराजः ऋषिप्राणानाम् उद्भवः तत्र अत्र प्रतिपाद्यते। विराजात्मनः ऋष्यादयः पृथक् प्राणाः समुत्पन्नाः। एते ये ऋषि पितृ देवासुर गंधर्व मनुष्य संज्ञकाः भिन्नाः प्राणाः समुद्भूताः ते सर्वे विराट्सु निगूढाः। एतेषां प्राणानामेव संघः वायुरिति उच्यते। भृगु अंगिरा अत्रि वशिष्ठ मत्स्य अगस्त्य मरीचि क्रतु पुलस्त्य पुलहादयः अन्ये च ऋषयः विराजः बभूवुः। भृगोः जमदग्नि वृत्समदो बहुवतुः। घोर प्रगाथ बृहस्पति गौतम नारदादय 21 अंगिरसः प्रसिद्धाः। प्रचेतसः दक्षः ततः नारद हर्यश्वादयः अंगिरगोत्रजाः ऋषयः बभूवुः। दक्षात् 6 विधाः दाक्षायणी प्रजाः उत्पन्नाः। ताभ्यः बहुविधः प्रजाश्च जाताः। मरीचिनः कश्यपः बभूव तस्मात् भिन्ना प्रजाः बभूवुः। एतेषां ऋषीणां नाम्ना प्रसिद्धानि गोत्रनामानि अपि प्रसिद्धानि। भृगु अंगिरा अत्रादयः याः गोत्रसंज्ञाः ताः तत्प्राणवशात् प्रक्लुप्ताः। कुत्रचित् एतेषां ऋषिप्राणानां द्रष्टॄणां विश्वामित्रादीनां नामभिः प्रसिद्धिः अभवत्। विराजः पितृप्राण उपरि वर्णितेषु प्राणेषु द्वयोः प्राणयोः उपमर्दनेन एकः अद्भुतः प्राणः समुद्भूतः यत् विद्वद्भिः पितृप्राण इति नाम्ना अभिहितम्। अस्य पितृप्राणस्य 7 प्रकाराः उक्ता। तेषु सोमसत् बर्हिषत् अग्निश्वात्त च एते त्रयः अमूर्ताः पितरः उक्ताः। हविर्भुज सामपः आज्यपः सुकालश्च इति एते 4 मूर्तपितरः उक्ताः। देवासुर प्राण निरूपण संदर्भे पितृप्राणेषु द्वयोः पितृप्राणयोः उपमर्दनेन विभिन्नाः प्राणाः समुद्भूताः। एते प्राणाः स्वरूपानुगुणं देवप्राणाः असुरप्राणाः वा वर्णिताः। स्वस्वप्रभेद समन्वितानाम् आदित्य मरुत रुद्र वसु सोमेति देवतानां 5 प्रमुखाः भेदाः वर्णिताः। एतासां देवतानां समूहः विश्वदेवा इति नाम्ना प्रसिद्धः। एते देवाः 33 संख्यकाः भूतादाः नाम हविर्भक्षकाः इति उक्ताः। एतेषु देवेषु केचित् सोमपाः केचित् असोमपाः इति वर्णिताः। ये अहोतदाः नाम हविर्भक्षकाः न सन्ति ते असुराः इति अभिहिताः। ते 99 संख्यकाः। असुर संहितेभ्यः देवेभ्यः सर्वं जगदिदं यथावत् उत्पन्नम्। मनुष्य गंधर्व प्राण निरूपणे संचेतनानां प्राणः मनुष्य प्राणः मृतानां च गंधर्व प्राणः इति वर्णितः। एतयोः मनुष्यात्मा महत् उच्यते यत् नृपक्षि पश्वादिकं योनिरूपम् आप्नोति। सत्त्वादि गुणत्रय समन्वितः क्षेत्रज्ञः आत्मा अन्यः कश्चित् अस्ति इति प्रतिपादितः। महदात्मा क्षेत्रज्ञात्मा च यम आश्रयते सह भूतात्मा नाम मनुष्यात्मा सर्वथा द्वयोः आत्मनोः आश्रयत्वात् श्रेष्ठत्वं भजते। अयमेव मनुष्यः मृत्योः पश्चात् गन्धर्वत्वम् आप्नोति। प्रेतस्य देहः दिवि यावत् यामिं यातनां भुनक्ति तावत् तस्य गन्धर्व नामधेयमिति अत्र प्रतिपादितम्। एवमेव ऋषिभ्यः पितरः पितृभ्यः देवासुराः देवासुरेभ्यः मनुष्याः मनुष्येभ्यः गन्धर्वाः संभवन्ति। तस्मात् एते 5 प्राणाः प्रपञ्चे प्रसिद्धाः इति वैराज सृष्ट्यधिकरणे आचार्यैः मधुसूदन ओझा महोदयैः प्रतिपादितम्। मौलिकानाम् अजान् निरूढांश्च आत्मानः निरूप्य एतान् अतिरिच्य ये केचन यौगिकाः आत्मानः वर्तन्ते तेषां निरूपणं विदधाति आचार्यः। हिरण्मयाण्डे ये 3 लोकाः भवन्ति ते मर्त्य अमृताग्निभ्यां नियन्त्रिताः। 3 लोकेषु प्रथमः लोकः पृथिवी तत्र हिरण्मयाग्निः अग्निः इति नाम्ना प्रसिद्धः। अंतरिक्षः लोकः मध्यमलोकः तत्रत्यः हिरण्मयाग्निः वायुः इति नाम्ना प्रथितः। उत्तमलोकत्वेन
प्रसिद्धे द्योलोके हिरण्मयाग्नि सूर्यः इति नाम्ना सुस्थितः वर्तते। एते त्रयः अग्नयः परस्परं समन्विताः वैश्वानर अग्निरिति उच्यन्ते। हिरण्यगर्भे विद्यमानानां त्रयाणाम् अग्निनां घर्षणतः वैश्वानरोऽग्निः समुत्पन्नः, यः लोकत्रये अपि प्रथितः। अग्निः नरः इति उक्तः। आपः नरं स्वगर्भे पूर्वं दधीरे, तस्मात् अपां नार इति नामधेयम्। नारस्य अयनम् अतः नारायण इति नाम प्रसिद्धम्। अमुं नारायणं सर्वे देवाः लोकपालाश्च अधितिष्ठन्ति, तस्मात् अयं देवः लोकपालश्च इति उक्तः। सर्वेपि यज्ञाः अस्मिन् नारायणे सन्निविष्टाः, तस्मात् अयं यज्ञः विष्णुश्चेति प्रसिद्धः। पुरुष शब्दस्य निर्वचनम् अत्र आचार्यैः प्रतिपादितम्। बहुभिः रूपैः अयं प्रतीयते, अतः पुरुषः इति प्रथमः अर्थः। पूर्षु शते अतः पुरुषः, तद्वत् पूर्षु वसति अतः पुरुषः। एवं च अखिलस्य प्रपञ्चस्य पुरस्तात् व्यक्तिभवनात् पूर्वं व्याप्तः आसीत्, तस्मात् पुरुषम् इति विवरणम् आचार्यैः अत्र उपस्थापितम्। अत्र वैश्वानर अग्नेः पुरुषः इति अपि विधानम्। अग्नेः वायुः रवेश्च प्रजापतित्वं विदितम्। अयं पुरुषः एतेषां त्रयाणां नियन्ता अस्ति, तस्मात् पुरुषः प्रजापतिः इति अपि उक्तः। अयमेव पुरुषः सहस्रशीर्षा सहस्रपात् इति विशेषणैः सम्बोधितः। अयं ब्रह्माण्डस्य अन्तः बहिश्च परिव्याप्तः भवति। मैत्रायणारण्यके अपि वैश्वानराग्नेः श्रेष्ठता प्रतिपाद्यते, यत् विश्वमिदं वैश्वानरेण नियन्त्रितं। यत्किञ्चित् विश्वे वर्तते तत्सर्वं वैश्वानरम् अतिरिच्य नास्ति इति आशयः प्रतिपादितः। एवं च उपासकानां कृते वैश्वानरः विष्णुः, ब्रह्मा शिवः सत्यः इति ब्रह्मा विष्णु शिव रूपं जगत्कारणमत्र प्रतिपादितम्। तृतीयाधिकारे दिव्याधिकरणे एतत् प्रतिपादितं यत् ब्रह्माण्डः अपोभिः सर्वतः परिवेष्टितः। सूर्यस्यापि उपरि अधः तथा च तम् उभयतः आपः तिष्ठति। ऋग्वेदे यजुर्वेदस्य माध्यन्दिनसंहितायां तद्वत् कौशितकी ब्राह्मणस्य 24 अपि अयम् आशयः स्पष्टीकृतः इति आचार्याः प्रमाणीकुर्वन्ति। प्रपञ्चे सर्वादौ समुद्रः आसीत्, तस्मात् सम्पूर्णं जगत् आपोमयमासीत्। आपः अग्निम् आदित्यं च भिन्नं भिन्नम् असृजत्। तस्मात् सूर्यः नित्यम् अद्भ्यः समुद्रात् उदेति इति रहस्यम् आचार्यैः अत्र उपस्थापितम्। समुद्रगर्भे सूर्यः विभाति, तस्मात् सूर्यस्य नारायण इति नामधेयम्। आपः क्रमात् सूर्यमण्डलं प्रविश्य ततः चन्द्रमण्डलं प्रविष्टः। ततः मेरुशिखरं प्राप्य पृथ्वीतलं प्राप्तवान्। पृथ्वीतले अमुं गंगा इति अहं जानामीति स्पष्टं मतम् उपस्थापयन्ति आचार्याः। अयमेव आपः यः द्रवत्वेन अभिहितः, तत् ब्रह्मणः प्राक् आसीत्। अन्यस्मात् उद्भूतं नास्ति, तस्मात् स्वयंभुः सर्वेभ्यः उपरि तिष्ठति, अतः परमेष्ठि। एवं च अन्तरहितः, तस्मात् अनन्तः इति विविधैः विशेषणैः अवस्थितः। अयमेव आपः रुद्रदेवस्य शिरसि स्थित्वा मरीचि इति नाम आदधाति। मेरुशिखरात् निःसृतः अयं द्रवः गंगेति नाम आदधाति। ऋग्वेदस्य मन्त्रमाश्रित्य आचार्याः प्रतिपादयन्ति यत् सूर्यस्य अग्नेः उषसः एकत्वम् अनेकत्वं वा स्वीक्रियते इति प्रश्नस्य अस्य समाधानम् एकेन मन्त्रेण विदधाति यत् सूर्यः एकः, अग्निः एकः, उषः एकः इति। एते सर्वे यद्यपि एकत्वम् आचरन्ति, तथापि भिन्नासु अवस्थासु भिन्नरूपेण तिष्ठन्ति। तैत्तिरीय ब्राह्मणे एतत् प्रतिपादितं यत् पूर्वाह्णे सूर्यः दिवि ऋक्भिः युज्यते, मध्याह्ने यजुर्भिः पूज्यते, तथा च सायं सामभिः पूज्यते। तस्मात् एकोऽपि एतस्य अनेकत्वं भाति। पंचदेवताधिकरणे याज्ञवल्क्य निरूपिता देवता सृष्टिः आचार्यैः प्रतिपादिता। अत्र
याज्ञवल्क्यं मतम् उपस्थाप्य आचार्यः प्रतिपादयन्ति यत् अद्भ्यः एषा समस्ता सृष्टिः समुद्भूता, यतोहि अयं सर्वम् आपनोति तस्मात् आपः इति नामाभिधानम्। पुनश्च यतोहि सर्वमेतत् अवृणोत् नाम आच्छादितं तस्मात् वाह इति अपां नामधेयम् इति निर्वचनपुरस्सरं प्रतिपादितम्। अतः सृष्टेः मूलं कारणम् आवरणमिति विदुषां मतम्। आपः पुरा सलिलरूपम् आसीत्। सलिले उत्तापकारणेन हिरण्मयाण्डं सम्बभूव। तनुभावात् आपः घनभावं प्रति आगत्य द्रवत्वम् आप्नोति। घने रसः अग्निरूपम् आप्नोति। आपः तम् अग्निं गर्भे दधिरे। तत्र शनैः अग्निः वायुरूपं प्राप्य आपः बहिरागतः। अयमग्निः हिरण्मयरूपः अण्डमिति उक्तम्। इदमेव अण्डं पुरुषरूपेण प्रकटः अभवत्। अयं पुरुषः प्रजापतिः आदौ भूरिति उच्चार्य पृथिवीं, भुवः इति उच्चार्य अन्तरिक्षं, स्वरिति उच्चार्य द्यौलोकम् एवमेव लोकत्रयं निर्मितवान्। प्रजाः कामायमानः अयं प्रजापतिः प्रजातिम् आत्मनि अदधात्। प्रजापतिः स्वां प्रतिमाम् अजिजनत् यां संवत्सरमिति बुधाः वदन्ति। प्रजापतेः प्रतिमा अतः संवत्सरं प्रजापतिरिति विद्वांसः परिगणयन्ति। अस्मात् संवत्सरात् देवाः असुराश्च जज्ञिरे। प्रजापतेः मुखात् देवाः अधरात् च असुराः सृष्टाः। ज्योतिर्मयाः देवाः अहः, तमोमयाः असुराः रात्रिः बभूव। परमेष्टिना सम्पादितेन दर्शपूर्णमास यज्ञाभ्यां सर्वव्यापी आपः संसृष्टाः। पृथिव्याम् अन्तः बहिश्च आपः तिष्ठन्ति। तद्वत् अत्युच्च सूर्यमण्डलाद् अपि आपः वर्षन्ति। तस्मात् सर्वव्यापी अयम् अत्युच्चे स्थाने तिष्ठन् परमेष्ठि इति नाम्ना विराजते। अयं परमेष्ठि अणुरणीयः महतो महीयान् इति प्रतिपादितः। इन्द्रेण दर्शपूर्णमास यज्ञः आचरितः। ततः वाक् निर्मिता या संपूर्ण विश्वे परिव्याप्ता। इन्द्रेण अग्निसोमाभ्याम् अयमेव यज्ञः सम्पादितः। तेन सोमः अन्नरूपम्, अग्निश्च अन्नादरूपम् अधिगतवान्। एवमेव दर्शपूर्णमास यज्ञेन प्रजापति, परमेष्ठि, इन्द्रः, अग्निः, सोमश्च इति पंचदेवताः जगद्रूपेण बभूवुः। एतेभ्यः देवेभ्यः यज्ञेन प्राप्तानि अन्नम्, अन्नादः, वाक्, प्राणः, आपः एतानि पंचतत्त्वानि जगतः स्वरूपमिति प्रतिपादितानि। तैत्तिरीय संहितायां वर्णितमिदं सृष्टितत्त्वम् एमुषाधिकरणे प्रतिपादयति आचार्यः। तत्र अपां विकारः मरः तस्मात् पृथिवी सृष्टा। आपः सत्यरूपाः तस्मात् सर्वथा निम्नगामित्वम् आप्नोति। सत्यान्वितात्मा नम्रः भवति। सत्यात् शान्तिः अधिगम्यते। आदौ सलिलमासीत् तस्मात् आपः समुद्भूताः। अपोभ्यः सत्यं, सत्यात् विद्युत्, विद्युतः प्रजापति समुत्पन्नाः। अयं प्रजापतिः प्राणः, वायुः, विश्वकर्मा च भिन्नरूपः भवति। आदित्यस्वरूपः सत्यः, दिव्य विद्युत्, अंतरिक्ष विद्युत् तथा च पृथुत्वेन अग्निः पार्थिव विद्युत् नाम्ना अभिहितः। एतत् रूपत्रयं प्रजापतेः एव रूपाणि। एवमेव त्रिविधः प्रजापतिः वायुरेव इति उक्तः। वायुना आहतेषु अप्सु यदा एष वायुः अन्तः प्रविशति तदा अपो वायुभ्यां फेनः उत्पद्यते। फेनादेव मृत्, उषः, सिकता, शर्करा, अश्म, अयः, हिरण्यादि गुणयुक्ता पृथिवी पृथुत्वम् अवाप्नोत्। एतैः अष्टभिः युक्ता पृथिवी अष्टक्षरा इति उक्ता। एतेषाम् अष्टपदार्थानाम् इतोपि विस्तृता चर्चा अत्र आचार्येण ग्रन्थे विहिता। मृत्सु, अप्सु, तेजस्सु, अनिलेषु, वाक्षु, सोमे, सौर्ये, आत्मनि च स्थितः अग्निः अष्टमूर्तिः इति नाम्ना अभिधीयते। वायु अपां संसर्गवशाद् भूः संसृष्टा तदा सा समुद्रे। यत् ग्रन्थस्य अध्ययनेन
ये सिद्धान्ताः मया अवगताः तेषां सिद्धान्तानाम् अत्र यथामति प्रस्तुतिः मया कृता। एवं च इतोपि ग्रन्थस्य सिद्धान्तान् ज्ञातुम् इतोपि अवसरः इष्यते, इतोपि श्रमः क्रियते इति एवं महतः ग्रन्थस्य अध्ययनम् इतोपि अहोभाग्यमिति अहं चिन्तयामि। एवम् अत्र अहं विरमामि।